नमः शनैश्चराय। नमः शनैश्चराय। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तनमामि शनैश्चरम्। सूर्यपुत्र महाभाग दीनबन्धो दयामय, भक्तानां दुःखहर्तारं प्रणमामि शनैश्चरम्। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्द पिप्पलादेन संस्तुतः। नमस्ते क्रूररूपाय, नमस्ते भक्तवत्सल, नमस्ते सर्वलोकानां कर्मफलप्रदायक। प्रसीद मम देवेश शनिदेव नमोऽस्तु ते। दुःखदारिद्र्यभयघ्नं कुरु मे करुणानिधे। आयु आरोग्यमैश्वर्यं पुत्रपौत्राभिवृद्धये, विद्यां यशश्च सौभाग्यं देहि मे शनिनायक। पापानि विनाशय त्वं, विघ्नान्नाशय सर्वदा। शत्रून् संहर मे नित्यं, भक्तिं मे हृदि वर्धय। शनैश्चर कृपा सिन्धो दीननाथ नमोऽस्तु ते। त्वत्पादपङ्कजं नित्यं स्मरामि शरणं गतः। शान्ताकारं दयासिन्धुं नीलवर्णं कृपाकरं, भक्ताभीष्टप्रदातारं वन्देऽहं शनिनायकम्। दीनानाथं महात्मानं सर्वलोकनमस्कृतं, पीडाहरं प्रसन्नं तं नमामि शनैश्चरम्। यस्य दृष्ट्या नृणां कष्टं कर्मबन्धो विनश्यति, तस्य पादाम्बुजं नित्यं भजामि शरणं गतः। कालचक्रप्रवर्तारं न्यायमार्गप्रदर्शकं, धर्मपालं करुणासारं वन्दे सूर्यसुतं प्रभुम्। मन्दगामिन् महातेजः सर्वदुःखनिवारक, अनाथनाथ शरण्यं त्वां प्रणमामि पुनः पुनः। धनं धान्यं सुखं सौख्यं राज्यं मानं च देहि मे, कर्मसु सिद्धिमत्यन्तं प्रसादात् ते शनैश्चर। रोगशोकभयं घोरं ग्रहपीडां च दारुणां, हर मे सूर्यतनय त्वत्कृपया भक्तवत्सल। सन्ततिं सौख्यमारोग्यं सद्बुद्धिं च शुभां मतिं, देहि मे करुणासिन्धो नीलाम्बरधर प्रभु। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम शनिदेव। कायेन वाचा मनसेन्द्रियैर्वा, बुद्ध्यात्मना वा प्रकृते स्वभावात्, करोमि यत्
प्रत्यक् सकलं परस्मै शनैश्चराय समर्पयामि भक्तानुग्रहकर्तारं नीलदीप्तं दयानिधिं स्मिताननं प्रसन्नाक्षं वन्दे मन्दगति प्रभुम् कर्ममार्गप्रदीपं त्वां सत्यधर्मरतं विभुम् अज्ञानतिमिरध्वंसि शनिदेव नमोऽस्तु ते दुःखदाहविनाशाय चिन्ताभारापहारी शरणागतवत्सल्यं दर्शयस्व दयानिधे गृहपीडां मनक्लेशं दारिद्र्यं विघ्नसञ्चयं त्वत्स्मरणे विनश्यन्तु सूर्यपुत्र नमोऽस्तु ते नीलाम्बरधरं देवं निष्कलङ्कं कृपाकरं भक्तहितगतसन्तोषं प्रणमामि शनैश्चरम् यत्र ते नाम संकीर्ति श्रद्ध्या परिकीर्त्यते तत्र सौख्यं शुभं शान्तिर्भवेदेव न संशयः आलु शीर्बलमेधाश्च धैर्यं भक्तिर्विवेकता त्वत्प्रसादात् प्रजायन्ते नीलवर्ण नमोऽस्तु ते अनाथानां परित्राता साधूनां हितकारकः पापतापप्रशमन शनिदेव नमोऽस्तु ते प्रभाते यः पठेन् नित्यं श्रद्धया संयतेन्द्रियः तस्य सौभाग्यवृद्धिः स्यात् कर्मसिद्धिश्च जायते सायं वा यदि वा प्रातः शनिवारे विशेषतः पठं भक्त्या लभेत् क्षेमो शनि कृपां सनातनी कलचरणकृतं दोषं वा कायजमनकृतं तत्सर्वं क्षम्यतां देव प्रसीद शनम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तनमामि शनैश्चरम् सूर्यपुत्र महाभाग दीनबन्धो दयामय भक्तानां दुःखहर्तारं प्रणमामि शनैश्चरम् कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरि शनैश्चरो मन्द पिप्पलादेन संस्तुतः नमस्ते क्रूररूपाय नमस्ते भक्तवत्सल नमस्ते सर्वलोकानां कर्मफलप्रदायक प्रसीद मम देवेश शनिदेव नमोऽस्तु ते दुःखदारिद्र्यभयघ्नं कुरु मे करुणानिधे आयु आरोग्यमैश्वर्यं पुत्रपौत्राभिवृद्धये विद्यां यशश्च सौभाग्यं देहि मे शनिनायक पापानि विनाशय त्वं विघ्नान्नाशय सर्वदा शत्रून् संहर मे नित्यं भक्तिं मे हृदि वर्धय शनैश्चर कृपा सिन्धो दीननाथ नमोऽस्तु ते त्वत्पादपङ्कजं नित्यं स्मरामि शरणं गतः शान्ताकारं दया
यस्य दृष्ट्या नृणां कष्टं कर्मबन्धो विनश्यति तस्य पादाम्बुजं नित्यं भजामि शरणं गतः कालचक्रप्रवर्तारं न्यायमार्गप्रदर्शकं धर्मपालं करुणासारं वन्दे सूर्यसुतं प्रभुम् मन्दगामिन् महातेजः सर्वदुःखनिवारक अनाथनाथ शरण्यं त्वां प्रणमामि पुनः पुनः धनं धान्यं सुखं सौख्यं राज्यं मानं च देहि मे कर्मसु सिद्धिमत्यन्तं प्रसादात् ते शनैश्चर रोगशोकभयं घोरं ग्रहपीडां च दारुणां हर मे सूर्यतनय त्वत्कृपया भक्तवत्सल सन्ततिं सौख्यमारोग्यं सद्बुद्धिं च शुभां मतिं देहि मे करुणासिन्धो नीलाम्बरधर प्रभु त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम शनिदेव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै शनैश्चराय समर्पयामि भक्तानुग्रहकर्तारं नीलदीप्तं दयानिधिं स्मिताननं प्रसन्नाक्षं वन्दे मन्दगति प्रभुम् कर्ममार्गप्रदीपं त्वां सत्यधर्मरतं विभुम् अज्ञानतिमिरध्वंसी शनिदेव नमोऽस्तु ते दुःखदाहविनाशाय चिन्ताभारापहारी शरणागतवत्सल्यं दर्शयस्व दयानिधे गृहपीडां मनक्लेशं दारिद्र्यं विघ्नसञ्चयं त्वत्स्मरणेन नश्यन्तु सूर्यपुत्र नमोऽस्तु ते नीलाम्बरधरं देवं निष्कलङ्कं कृपाकरं भक्तहितगतसन्तोषं प्रणमामि शनैश्चरम् यत्र ते नाम संकीर्ति श्रद्धा परिकीर्त्यते तत्र सौख्यं शुभं शान्ति भवेदेव न संशयः आलु शीर्बलमेधाश्च धैर्यं भक्तिर्विवेकता त्वत्प्रसादात् प्रजायन्ते नीलवर्ण नमोऽस्तु ते अनाथानां परित्राता साधूनां हितकारकः पापतापप्रशमन शनिदेव नमोऽस्तु ते प्रभाते यः पठेन् नित्यं श्रद्धया संयतेन्द्रियः तस्य सौभाग्यवृद्धिः स्यात् कर्मसिद्धिश्च जायते सायं वा यदि वा प्रातः शनिवारे विशेषतः पठं भक्त्या लभेत् क्षेमो शनि कृपां सनातनी कलचरणकृतं दोषं वा कायजमनकृतं तत्सर्वं क्षम्यतां देव प्रसीद शरणम् नीलाञ्जनसमाभासं
रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तनमामि शनैश्चरम् सूर्यपुत्र महाभाग दीनबन्धो दयामय भक्तानां दुःखहर्तारं प्रणमामि शनैश्चरम् कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्द पिप्पलादेन संस्तुतः नमस्ते क्रूररूपाय नमस्ते भक्तवत्सल नमस्ते सर्वलोकानां कर्मफलप्रदायक प्रसीद मम देवेश शनिदेव नमोऽस्तु ते दुःखदारिद्र्यभयघ्नं कुरु मे करुणानिधे आयु आरोग्यमैश्वर्यं पुत्रपौत्राभिवृद्धये विद्यां यशश्च सौभाग्यं देहि मे शनिनायक पापानि विनाशय त्वं विघ्नान्नाशय सर्वदा शत्रून् संहर मे नित्यं भक्तिं मे हृदि वर्धय शनैश्चर कृपा सिन्धो दीननाथ नमोऽस्तु ते त्वत्पादपङ्कजं नित्यं स्मरामि शरणं गतः शान्ताकारं दयासिन्धुं नीलवर्णं कृपाकरं भक्ताभीष्टप्रदातारं वन्देऽहं शनिनायकम् दीनानाथं महात्मानं सर्वलोकनमस्कृतं पीडाहरं प्रसन्नं तं नमामि शनैश्चरम् यस्य दृष्ट्या नृणां कष्टं कर्मबन्धो विनश्यति तस्य पादाम्बुजं नित्यं भजामि शरणं गतः कालचक्रप्रवर्तारं न्यायमार्गप्रदर्शकं धर्मपालं करुणासारं वन्दे सूर्यसुतं प्रभुम् मन्दगामिन् महातेजः सर्वदुःखनिवारक अनाथनाथ शरण्यं त्वां प्रणमामि पुनः पुनः धनं धान्यं सुखं सौख्यं राज्यं मानं च देहि मे कर्मसु सिद्धिमत्यन्तं प्रसादात् ते शनैश्चर रोगशोकभयं घोरं ग्रहपीडां च दारुणां हर मे सूर्यतनय त्वत्कृपया भक्तवत्सल सन्ततिं सौख्यमारोग्यं सद्बुद्धिं च शुभां मतिं देहि मे करुणासिन्धो नीलाम्बरधर प्रभु त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम शनिदेव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै शनैश्चराय समर्पयामि भक्तानुग्रहकर्तारं नीलदीप्तं दयानिधिं स्मिताननं प्रसन्नाक्षं वन्दे मन्दगति प्रभुम् कर्ममार्गप्रदीपं त्वां सत्यधर्मरतं विभुम् अज्ञानतिमिरत्वं
दुर्गदाह विनाशाय चिन्ताभारापहारी शरणागतवत्सल्यं दर्शयस्व दयानिधे गृहपीडां मनक्लेशं दारिद्र्यं विघ्नसञ्चयं त्वत्स्मरणे विनश्यन्तु सूर्यपुत्र नमोऽस्तु ते नीलाम्बरधरं देवं निष्कलङ्कं कृपाकरं भक्तहितगतसन्तोषं प्रणमामि शनैश्चरम् यत्र ते नाम संकीर्ति श्रद्ध्या परिकीर्त्यते तत्र सौख्यं शुभं शान्ति भवेदेव न संशयः आलु शीर्बलमेधाश्च धैर्यं भक्तिर्विवेकता त्वत्प्रसादात् प्रजायन्ते नीलवर्ण नमोऽस्तु ते अनाथानां परित्राता साधूनां हितकारकः पापतापप्रशमन शनिदेव नमोऽस्तु ते प्रभाते यः पठेन् नित्यं श्रद्धया संयतेन्द्रियः तस्य सौभाग्यवृद्धिः स्यात् कर्मसिद्धिश्च जायते सायं वा यदि वा प्रातः शनिवारे विशेषतः पठं भक्त्या लभेत् क्षेमं शनि कृपां सनातनी कलचरणकृतं दोषं वा कायजमनकृतं तत्सर्वं क्षम्यतां देव प्रसीद शनम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तनमामि शनैश्चरम् सूर्यपुत्र महाभाग दीनबन्धो दयामय भक्तानां दुःखहर्तारं प्रणमामि शनैश्चरम् कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्द पिप्पलादेन संस्तुतः नमस्ते क्रूररूपाय नमस्ते भक्तवत्सल नमस्ते सर्वलोकानां कर्मफलप्रदायक प्रसीद मम देवेश शनिदेव नमोऽस्तु ते दुःखदारिद्र्यभयघ्नं कुरु मे करुणानिधे आयु आरोग्यमैश्वर्यं पुत्रपौत्राभिवृद्धये विद्यां यशश्च सौभाग्यं देहि मे शनिनायक पापानि विनाशय त्वं विघ्नान्नाशय सर्वदा शत्रून् संहर मे नित्यं भक्तिं मे हृदि वर्धय शनैश्चर कृपा सिन्धो दीननाथ नमोऽस्तु ते त्वत्पादपङ्कजं नित्यं स्मरामि शरणं गतः शान्ताकारं दयासिन्धुं नीलवर्णं कृपाकरं भक्ताभीष्टप्रदातारं वन्देऽहं शनिनायकम् दीनानाथं
यस्य दृष्ट्या नृणां कष्टं कर्मबन्धो विनश्यति तस्य पादाम्बुजं नित्यं भजामि शरणं गतः कालचक्रप्रवर्तारं न्यायमार्गप्रदर्शकं धर्मपालं करुणासारं वन्दे सूर्यसुतं प्रभुम् मन्दगामिन् महातेजः सर्वदुःखनिवारक अनाथनाथ शरण्यं त्वां प्रणमामि पुनः पुनः धनं धान्यं सुखं सौख्यं राज्यं मानं च देहि मे कर्मसु सिद्धिमत्यन्तं प्रसादात् ते शनैश्चर रोगशोकभयं घोरं ग्रहपीडां च दारुणां हर मे सूर्यतनय त्वत्कृपया भक्तवत्सल सन्ततिं सौख्यमारोग्यं सद्बुद्धिं च शुभां मतिं देहि मे करुणासिन्धो नीलाम्बरधर प्रभो त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम शनिदेव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै शनैश्चराय समर्पयामि भक्तानुग्रहकर्तारं नीलदीप्तं दयानिधिं स्मिताननं प्रसन्नाक्षं वन्दे मन्दगति प्रभुम् कर्ममार्गप्रदीपं त्वां सत्यधर्मरतं विभुम् अज्ञानतिमिरध्वंसी शनिदेव नमोऽस्तु ते दुःखदाहविनाशाय चिन्ताभारापहारी शरणागतवत्सल्यं दर्शयस्व दयानिधे गृहपीडां मनक्लेशं दारिद्र्यं विघ्नसञ्चयं त्वत्स्मरणेन नश्यन्तु सूर्यपुत्र नमोऽस्तु ते नीलाम्बरधरं देवं निष्कलङ्कं कृपाकरं भक्तहितगतसन्तोषं प्रणमामि शनैश्चरम् यत्र ते नाम संकीर्ति श्रद्धा परिकीर्त्यते तत्र सौख्यं शुभं शान्तिर्भवेदेव न संशयः आलु शीर्बलमेधाश्च धैर्यं भक्तिर्विवेकता त्वत्प्रसादात् प्रजायन्ते नीलवर्ण नमोऽस्तु ते अनाथानां परित्राता साधूनां हितकारकः पापतापप्रशमन शनिदेव नमोऽस्तु ते प्रभाते यः पठेन् नित्यं श्रद्धया संयतेन्द्रियः तस्य सौभाग्यवृद्धिः स्यात् कर्मसिद्धिश्च जायते सायं वा यदि वा प्रातः शनिवारे विशेषतः पठं भक्त्या लभेत् क्षेमो शनि कृपां सनातनी कलचरणकृतं दोषं वा कायजमनकृतं तत्सर्वं क्षम्यतां देव प्रसीद शरणम्